अस्य पादेन न्यासः क्रियते। त्रिष्टुप् इत्यादीनां पादेन एकैकेन पादेन न्यासः क्रियते। पदन्यासः अस्यैव नाम पदन्यास, एकैकेन पदेन न्यासः क्रियते। त्रिष्टुप पदानि शिखाललाट दृक्करणयुग्गोष्ठरसनासु सकण्ठबाहु हृदगुक्षिकटिगुह्योरुजानुषु जङ्घाचरणयोः च न्यसेत। तो तत्र त्रिष्टुवृजायाः जातवेदसे सुनवाम, ये एकः जातवेदसे को भवति शिखायां, सुनवाम ललाटे, सोमम दिक्र चक्षुषि, सोमम आरातीयतो कर्णयुगले नि कर्णयुगले नि भवति ओष्ठयुगे दहाति वेदः कंठ बाहु अत्र मन्ये कर्ण इति उभयो एकैकं पदम् एकैकस्मिन् अङ्गे न्यस्यते। एवमेव आहत्य 14 अङ्गेषु 14 पदानि भविष्यन्ति। सनः परिषदति, ये परिषदति अस्य विच्छेदः परिषदति इत्यस्य परिषदति इति विच्छेदः भवति। तत्र पादपूर्णाय ये रेफः शकारस्य उपरि गतः। दुर्गाणि विश्वा नावा इव सिन्धुं दुरिताति अग्निः, दुरिताति अग्नि अति अग्निः दुरितात्यग्निः। तो एवं 18 पदानां न्यासः भवति। शिखा ललाट नेत्रयुगे जातवेदसे सुनवाम सोमम आराति यतो निदहाति वेदः सनः परषदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितात्यग्निः। न तो अत्र नेत्रयोः पृथक् पृथक् न क्रियते। जातवेदसे शिखायां सुनवाम ललाटे, जातवेद सुनवाम सोमम नेत्रयोः, अराति यतो अराति कर्णयोः, यतो ओष्ठे, निदहाति रसनायां, वेदः कंठे, सनः यद्वा सः सा भवति बाहुभ्यां, नः हृदये, सनः परिकुक्षौ, परिषदति शदति कट्यां, परिषदति दुर्गाणि लिंगे, दुर्ग विश्वा उर्वौ, उर्वा विश्वा नावा जंघायां, नावा इव जंघायां, जानुनी नावा इव जंघायां, दुरितानि चरणयोः, दुरितानि अग्निः चरणयोः। एवं भवति देहन्यासानन्तरं ध्यानजप इत्यादीनां न्यासानन्तरम् आदौ वर्णन्यासः, तदनन्तरं न आदौ षडङ्गन्यासः, तदनन्तरं मन्त्राक्षरन्यासः, तदनन्तरं भवति पदन्यासः। पदं कृत्वा 14 अङ्गेषु एकैकस्य पदस्य न्यासः क्रियते। तत्र शारदातिलके शराब्धि द्विषु एकवह्निद्वैकैकद्विपावकैः द्व्यग्नि पदानि हि शारदातिलके अस्य न्यासविधानम् एवं वर्तते। अस्य ध्यानं पठ्यताम् ओप्यत् यदि विद्युते काला कुलहरिगलसंस्था आकुलहरिगलसंस्था ऋशङ्खासिकेटी उद्यत विद्युत कराला कुल हरिगल संस्था हरिशंखा सिखेटे विश्वा साक्ष त्रिशूला दरिगण भयदाम तर्जनी कर्जनीन चाददाना चर्मात्विद घूर्णदोर्भि प्रहरण निपुणा भिर्भृता कन्यका विद्या काष्ठा नविष्टा त्रिनयन लसिता चापि कात्यायनीवः। एवं कात्यायन्याः एवं विधः ध्यानं वर्तते। मंत्रप्रयोगे नियमः। दीक्षा प्रवर्तते पूर्वं यथावत् देशिकोत्तमैः, ततो अस्त्रकृप्तिः संप्रोक्ता स्यात् प्रयोग विधानतः। मंत्रप्रयोगे नियमः।
अस्याः आग्नेयत्वात् अस्य कात्यायिनी दुर्गा एव अस्य अ, दृष्टुमन्त्रस्य दीक्षात्री वर्तते। दीक्षा प्रवर्तते पूर्वं यथावत् देशिकोत्तमे यथावत् पूर्वोक्ते यन्त्रादिकं निर्माय तत्र कुम्भं स्थाप्य घटं संस्थाप्य घटे वर्णाक्षर वर्णौषधिक्वाकेन घटं पूर्य पञ्चगव्येन वा जलेन वा घटं पूर्य तत्र मन्त्रणं कृत्वा तदनन्तरं तस्मिन् तेन जलेन जपादिकं विधाय शिष्यस्य पूजनं क्रियते। सर्वत्र गुरोः सकाशात् एव अधिगता विद्या अधिगतो मन्त्रः फलितार्थं भवति। यन्त्रं षड्गुणितं कृत्वा दुर्वर्णलसितास्त्रकं तत्र यन्त्रं भवति हिल्लेखा आवरणपूजायां त्रिष्टु आदौ शक्तिबीजं ह्रीम् इत्यस्य नामाक्षराणि लिखित्वा और तस्य नवमपटले वर्णित विधिं तत्सर्वादौ ह्रीं बीजं विलिख्य त्रिकोणं तस्य बहिरात् षट्कोणं विलिख्य तस्मिन् दुः इति तत्र अष्टदलेषु षड्दलेषु दुः इति लिखित्वा अष्टदलं विलिख्य नहीं तत्र प्रपञ्चसारी हृल्लेखा भवति त्रिकोणे नामाक्षराणि दुः इति यन्त्रस्य अष्टदले पद्मपीठे त्रिष्टुवा शक्तिः नवशक्तिसहिता अर्च्यते। तत्र त्रिष्टुवा शक्तिः जया विजया भद्रा भद्रकाली दुर्मुखी व्याघ्रसिंहमुखी दुर्गा त्रिष्टुपो नवशक्तयः एतासाम् अष्टकोणेषु अर्चना क्रियते। तो जयायै विजयाय नमः तत्र एका शक्तिः या नवशक्तयः अष्टदले तस्य एका अष्टदले एका बहिः तस्य अष्टदलात् बहिरात् पूज्यते। एवं निर्माय त्रिष्टुयन्त्रं निर्माय तत्राधाय घटं गव्य क्वातमोत्रपयों वसां पंचगव्येन जलेन वा और गोमूत्रेण और क्वाथः वर्णौषधि वर्णाक्षर क्वाथेन एकेन पूर्णं कृत्वा तत्र एकैकृत्य सर्वम् आहत्य यद्वार येषु कश्चिदन्यतमम् आदाय तेन पूर्णं कृत्वा और विभावसं सूर्यं तस्मिन् आवाह्य आवृतिर्बहिरग्न्यादि पादाष्टकविनिसृतां निवेश्रिताः मूर्तिरभ्यर्चयेदग्निर्जातवेदादिकाः क्रमात् तस्य बहिः अग्न्यादि पादाष्टकं विनिसृत्य अग्नेः यत् अष्टपादा जातवेद सप्तजिह्व हविवाहन अश्वोदरज वैश्वानर कौमारतेज विष्णुमुख देवमुख इति अष्टमूर्तीनां पूर्वादिदिक्षु एकैक पूर्वादिदिक्षु एतासां पूजनं कृत्वा पृथ्वी अप अम्ब अनिलो रान अप्यात्मनि पदसंयुताम् अर्चयेत् दिक्षु कोणेषु निवृत्त्यादिर्यथाक्रमम् आदौ पृथिव्यादीनां लं बं रं यं हं तत्र लं दृग्यात्मने वफ जलात्मने रन अज्ञात्मने एवं लिखित्वा येषां शक्तीनां अर्थात् निवृत्तिप्रतिष्ठा विद्या शान्ति शान्त्यातीत शक्तीनां न अत्र आकाशः नास्ति अत्रैव हम् इति न प्रयुज्यते चतुर्णामेव तत्त्वानां पूजनं कृत्वा तदनन्तरं येषां निवृत्तिप्रतिष्ठा विद्या शान्ति तत्र शान्त्यातीत आकाशस्य शान्त्यातीत कलावर्ज्या कलानां वर्ज्य कलानां पूजनं विधेय दिक्षु एकादश संख्यास्युर् जारणाख्या वर्णशक्तयः जारणात्या वर्णशक्तयः लोकपालाश्च तत्थेति विधिनेति समर्थयेत् दिक्षु एकादश संख्यास्युर् जारणात् अर्थात जकारः जातवेदसे सुनवाम इति जकारः वर्णः यत्र प्रथमः एतेषां जकारादिवर्णानाम् अग्रे पूजनं कुर्यात्।
अभिच्य पुनः शिष्यम अचेत जातम जागृता एक को आसीत चारण है ये। तत्राधाय घटम अच्छा घटस्य आधानं जातम इदानीम आवृत्तिर्बहिर्ज्ञादी पादाष्टक विनिसृता मूर्तिरभ्यर्चयेत अग्निर्जातवेदारिकात् क्रमाः दिक्षु एकादश संख्यासु विचारणाद्या वर्णशक्तया दिक्षु पूर्वादि दिक्षु और विदिक्षु जकारादि वर्णानाम न जकारादि अत्र जागृता जातवेद से नहीं इत्र जकारादि वर्णानां जागृता तपनी वेदगर्भा दहन रूपिणी अत्र एकेकस्य जातवेदसे इति पदस्य जकारस्य शक्तिः जागृता तकारस्य तपनी वेदगर्भा वकारस्य दहनरूपिणी भवति दकारस्य शक्तिः से इत्यस्य शक्तिः सेन्दुखण्डा एवं जातवेदसे सुनवाम तत्र सुनवाम इत्यस्य कश्चित् शुम्भहन्त्री इति लिखितं तत्र शुम्भहन्त्री तत्र स्थान इत्यादि भेदेन तत्र शकार सकार इति स्थानभेदे नास्ति बहु विप्लवः शुम्भहन्त्री इति सकारस्य जातवेदसे सुनवाम सा नवश्चारिणी तो अस्मिन् जागृता तपनी वेदगर्भा दहनरूपिणी सिन्धुखण्डा शुम्भहन्त्री स नवश्चारिणी वागीश्वरी मत किं वर्तते मदवः मदं वहति इति मदवः सोमरूपा मनोजवा मरुदवेगा रात्रिसंज्ञा तीव्रकोपा यशोवती तुयात्मिका नित्या दयावती धारिणी तिरस्क्रिया वेदमाता दमनप्रिया समाराध्या नंदिनी अत्र प्रथमम् अक्षरम् आदाय ये जातवेद से सुनवाम सोमरातीयतो इत्येव मंत्रः अत्र निष्पद्यते षष्ठी च दंडिनी इत्यगमा दुर्गा गायत्री संज्ञिका निरवध्या विशालाक्षी श्वासुर्वाहा जननादि वेदना वह्निकरभा च सिंहवाहा वया तथा ध्रुवा दुर्विषया दुर्विषः चैव रिरंसा तापहारिणी त्यक्तदोषा निस्सपतना चत्वारिंशत् चतुर्युधा चत्वारिंशत् चतुर्युधा चतुश्चत्वारिंशत् वर्णाक्षर प्रति अक्षरस्य इमा शक्तयः भवन्ति अक्षरशक्तियाः जागृता इत्यादिकम् इति विवरणकारः औषधिभ्यः पुनः शिष्यं कुम्भारीं गुरुराहरे एवं अभिपन्त्र्य गुरुः शिष्यं कुम्भारीन् आहरेत् ईदृशं यन्त्रमारुह्य जिपेत् शिष्यः सुयन्त्रितः ईदृशं यन्त्रं निर्माय शिष्यः सुयन्त्रितः एनं जपेत् एनां विद्यां जपेत् मन्त्राक्षरसहस्रं तु सिद्ध्यर्थं गुरुसन्निधौ गुरोः सन्निधौ एकसहस्रमन्त्राक्षरं मन्त्राक्षराणि कति सन्ति अस्मिन् चतुश्चत्वारिंशत् चतुश्चत्वारिंशत् मन्त्रसहस्राणि चतुश्चत्वारिंशत् सहस्र परिमितं जपं गुरोः सन्निधौ शिष्यः जपेत् सर्वजापेषु चाग्नेया गायत्र्या द्विगुणो जपः तो सत्र गायत्र्या द्विगुणो जपः गायत्री भवति चतुर्विंशति अक्षरात्मिका और ये भवति चतुश्चत्वारिंशत् अक्षरात्मिका तो गायत्र्या यदि आग्नेया गायत्री अस्य नाम एव आग्नेया गायत्री एका प्रथमा गायत्री भवति ब्रह्म गायत्री द्वितीया भवति आग्नेया गायत्री तो अस्याः गायत्र्याः द्विगुणं द्विगुणितं जपः भवति अर्थात् द्विगुणितं जपः अस्य भवति गायत्र्याः शिवमणि जी आगतः जी जी स्वामी चरणार्थ तत्र लिंग न प्रेष्यते किम् प्लीज महोदय से पात्र तेषां नंबर नास्ति मम पार्श्वे कमिट्ना ये रामसलाही महाभागस्य पार्श्वे भविष्यति रामसलाही महाभागः अस्ति अस्तु पाङ्गिलायां प्रेषयामि इदानीमेव स्वामी चरण
हाँ जी। अष्ट ये पश्चात् ते स्वयं यदि एकवारं येषां अत्र सूच्यां येषाम् अविधानम् आगच्छेत् तर्हि ते स्वतः स्वतः ततः सन्धातुं शक्ष्यन्ते। जी जी स्वामीचरण। तो दीक्षा प्रवर्त्यते पूर्वं यथावद्देशिकोत्तमैः ततोऽस्त्र कृतिः सम्प्रोक्ता स्यात् प्रयोगविधिस्तथा। दीक्षा तदनन्तरं पुरस्चरणं तदनन्तरं काम्यप्रयोगादिषु प्रवृत्तिः इति विन्यस्तदेहस्थो कुर्याज्जप्यादिका क्रिया। तो प्रथमवारं यदानीं गुरोः सकाशात् गुरोः सन्निधौ अक्षरसहस्रसङ्ख्या जपः क्रियते तदनन्तरं भवति अभिषेकः दीक्षा वा। ततोऽस्त्रकृप्तिः सम्प्रोक्ता स्यात् प्रयोगविधिस्तथा दीक्षा दीक्षकाक्षराण्यादौ शक्त्यावेश्य ततो बहिः यन्त्रं षड्गुणितं कृत्वा इति यत् अस्माभिः पठितं दुर्वर्णलसितादय इत्यस्य अर्थः लकार सकार इत्यादीनाम् अर्थः दुर्वर्ण एव भविष्यति। तत् अनेन टीकाकारेण अपि न कृतम्। दुर्वर्णलसिता लसितास्त्रकं षड्गुणितं यन्त्रम्। दुः वर्णः दुर्वर्ण इति दुः दुः इत्यनेन यतो दुर्गा इति सम्बन्धात् दुर्गाणि विश्वा नावीव सिन्धुं दुरितात्यग्निः तत्र दु इति वर्णलाञ्छितं षट्कोणं लिखेत् इति तत् अस्माभिः अधीतम्। इदानीं त्रिष्टुभे वर्णशक्तीनां विधानं जातं। क्षीराज्य चतुश्चत्वारिंशत् अक्षरसहस्रसङ्ख्या जपः गुरोः सन्निधौ विधाय तिल तिलराज्य राज्य राजी इति नाम भवति। राजी नाम राई इति देशभाषायाम् इस संस्कृत पदं राई राजी एव देशभाषां राई इति नाम्ना निर्दिश्यते। तिलराज्य तिलराज्य राज्य तिल तिल आज्य राजी अनलक्षीर तिलराजी अनलक्षीरः अनलक्षीर अनलक चित्रक यद्वा पाठी व्यालस्तथोषणः भावप्रकाशनिघण्टु इत्यस्मिन् हरित्यक्त्यादिवर्गे चित्रक अनलनाम चित्रक नाम कश्चित् औषधिर्भवति। अनल इत्यस्य पर्यायः तस्य वृक्षस्य समिधा। तिलराजी तिलराज्य सर्भिः तिलराजी अनलक्षीरवृक्ष इत्थम हविः आज्यतैः। तत्र राजी इत्यस्य आज्य इति विच्छेदः कृते सति पुनः द्विरुक्तिर्भविष्यति। सर्पिः सिक्ते क्रमात् धूमः साधये दीप्सितं नृणाम्। एवं विधेन आज्येन होमेन अभीप्सितं सिद्ध्यति। चत्वारिंशत् चतुश्शतसमन्वितं चतुस्सहस्रसंयुक्तं प्रोक्तैर्द्रव्यैर्हुतक्रिया। चत्वारि चत्वारिंशत् च चतुश्चत्वारिंशत् संख्या चतुस्सहस्र चतुश्चत्वारिंशत् संख्या जपः आहुति इति संख्या आहुतीनां भवति। प्रोक्तैर्द्रव्यैर्हुतक्रिया एवं संसिद्ध मंत्रस्य स्युः अस्त्राद्या क्रिया मता। तो अस्त्रादि क्रिया एवं संसिद्ध मंत्रस्य एव सिद्ध्यन्ते। त्रिष्टुप् इत्यस्य लक्षणानि भवन्ति चत्वारिंशच्च वर्णानामस्त्रमिष्यते विलोमपाठो वर्णानाम् अस्त्रमाहुर्मनीषिणः। तो सकृत्पाठः अनुलोमेन भवति मंत्रः त्रिष्टु और यदि विलोमः भवति तद्भवति अस्त्र। यथा गायत्र्या
ये ब्रह्मास्त्र इति केषाञ्चित् मते बगुलामुखी एव ब्रह्मास्त्र इति मन्यते तन्न गायत्री एव यदि गायत्री तत्सवितुर इत्यादि इत्यादि क्रमेण पठ्यते सा भवति गायत्री यदि विपरीतं भवति विपरीतं पठ्यते तयादजो प्रणो यो योधि हिमधि स्यवदीर्घोभाण्यान रेरुवा तु वीसा तत्स्वभुवा भू यदि अस्य नाम भवति ब्रह्मास्त्रम् अस्य नाम ब्रह्मास्त्रं तद्वत् अस्य जातवेदस्य मन्त्रस्यपि यदि विपरीतं पठ्यते विपरीतः पाठः जपः वा क्रियते तस्य नाम भविष्यति जातवेदास्त्रम् आग्नेयास्त्रम् तद्भवति गणित्यरातितुः धुंसिवनेन श्वाविनिरगाधु तिदशरीपनः स दोबेति हादनितो यतीरा मम सोमवान सुसेदवे तजा विलोम जपः भवति अस्त्र पूर्वतने प्राक्तने श्लोके यत् प्रोक्तम् अस्त्रः सिद्ध्यति अर्थात् तेन वर्णानाम् अस्त्रमाहुर्मनीषिणः विलोमपाठो वर्णानाम् अस्त्रमाहुर्मनीषिणः तत्र एवं संसिद्धमन्त्रस्य स्युर् अस्त्राद्याः क्रियामता यदि मन्त्रः उक्तरीत्या जप्तेन मन्त्रः यदि सिद्ध्यति तस्यैव नाम भवति अस्त्रम् तो तत् मन्त्रम् एवं साधयित्वा यदि अस्त्रं जप्यते तर्हि विपरीतं जप्यते वर्णशः विपरीतं पदशः विपरीतं यथा गायत्री पदशः विपरीतं दण्डः भवति ब्रह्मदण्डः तद्वत् अस्यापि अक्षरशः विपरीतं वर्णशः विपरीतं भवति अस्त्रम् सांग सप्रतिपत्तितः सद्गुरु पदद्वन्द्वप्रणामक्रियो पठ्यताम् जाप्योत्यादिशदन्तकोऽन्तविगतो वर्णप्रतीपस्तदा 35 गुरुवादेशविधानतश्च विधिवध्यातो मनुर्मन्त्रिणा तत्तत्कार्यसमाप्तये किल दान्तो मेलई तो सांग मंत्र सांग पुरा यत्रोक्तं हृदयादिषडंग रीत्या अतिदुर्गादि पदपादवर्ण प्रतिलोमानां जपे नियमः सांग पदपत्तिरुत्तर क्रूरकर्मणि वक्ष्यमाणानाम् एका तत्र क्रूरकर्मसु अपि अस्य मन्त्रस्य विनियोगः भवति अथवा उक्ता एव अष्टभुजाति क्रूराध्येया सहस्रभुजा सहस्रनयना वा यदि प्रति भुजायाम् अष्ट सहस्रभुजासु दिव्याः भयङ्कराणि आयुधानि धार्यन्ते अतैव तस्य क्रूरत्वं क्रौर्यं तत्र अभिप्रेतम् अन्त्यादिपदन्तकः अतिदुर्गा अन्तविगतः अवसानात् आरभ्य विलोमेन गतः पदपादप्रतिलोमा प्रतिलोमौ विरित्यः वर्णप्रतिलोमानां पृथग्ग्रहणं वक्ष्यमाणप्रयोगः प्रतिपत्तयश्च गुरुवादेशेनैव ज्ञातव्या इत्याह गुरुवादेश इति मन्त्रिणा तत्तत्कर्मोचित योग उक्तः अग्रे पठ्यताम् अनुलोम जपे अंधानामपि पाठो अनुलोमका प्रतिलोमानि तानि स्युः प्रतिलोम विदौ अंतपाद प्रतीपे हि तथा तानि भवन्ति वर्ण प्रतीपे हि तथा मात्रा प्रतिलोमके प्रतिपत्ति विशेषाश्च तत्र तत्र विचक्षणा गुरुवादेश विधानेन प्रविध्यानतान्यथा तथा प्रोक्त संख्यासाद्धुत क्लुप्तिस्वभावे इति गुरुवादेश विधानेन प्रविदध्यात् न चान्यथा तत्र गुरुणा अक्षरशः एनं मन्त्रम् अधीत्य तदनन्तरम् अस्य प्रयोगादिषु प्रवृत्तः स्यात् एकः कश्चित् अविचाराणि कर्मसु विनियुयुक्षति स्म क्रूरकर्मसु एनं मन्त्रम् किन्तु किं पठ्यते दुर्गां देवीं कर्मफलेषु दुष्टाम् अस्य मन्त्र प्रथमं भवति
जातसे सुनां सोमरातिर सनपरिदुगांश नाविसनु दाते तदनन्तरं भवति तामग्निवर्णां तपसा ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टाम् इति स्थाने दुष्टाम् इति जपति। तो यः दुर्गादेवीं दुष्टाम् इति सम्बोधयति, तो तस्य किं भविष्यति? तस्य तु सम्पूर्णं तस्यैव उपरि निपतिष्यति। जुष्टाम् इति युक्ते स दुष्टाम् इति पठति। तद्वत् यहापि एकैकः अक्षरः सनः पर्षदति दुर्गाणि विश्वा। पर्षदति पर्षत् इति अत्र धातुः परिपूर्वकं शद इति धातुः शदलरि यद्वा कश्चित् धातुः भवति तम् अर्थं गुरो क्रमात् यो अर्थः मिलति तमर्थं मनसि निधाय अस्य जपादिकं करणीयम् इत्येव अस्य अभिप्रायः। स्वातन्त्र्येण नहीं। तो यदि विलोमः जप्यते, यदि सकृत् जप्यते तर्हि तु प्रोक्त किमासीत् राजैः तिलराज्यनलक्षीरवृक्षेदो हविराज्यगैः सर्पिसिक्ते क्रमात् होमः साधयेदीप्सितं नृणाम् इति भवति। यदि अस्त्रं साध्यते अस्त्रसाधनं क्रियते तर्हि अस्य प्रतिलोमेन जपः भवति। प्रतिलोमजपस्य नियमः होमस्य नियमः होमनियमः भवति। जपपुरोक्तसङ्ख्यश्चात् हुतकृत्यस्तथा भवेत्। आदौ जपः तदनन्तरं हुतः होमः तदनन्तरं तर्पणं क्षीरवृक्षसमिद्राजि तिलहव्यघृतैक्रमात्। क्षीरवृक्षसमिद्भिः राई इत्यनेन और तिलवृक्ष इत्यनेन क्रमशः होमः क्रियते। प्रतिलोममन्त्रस्य पृथक् साधनकर्तव्यम् इत्याह जपपुरोक्तसङ्ख्या इति। तो पूर्वोक्त 44 संख्या जपः भवति और केवलं यदि विपरीतं जपः अत्र किं भविष्यति जातवेद अस्त्रमन्त्रं मन्त्रेण यदि होमः क्रियते तर्हि अस्य जपसङ्ख्या किं तत्र होमद्रव्यं पृथक् भवति अथवा पञ्चगव्योत्थ चरुणाहुतमुच्यते। पञ्चगव्योत्थ चरुः यत् निर्मीयते तत्र तस्मिन् कतिचित् ये किं भवति श्यामाकतण्डुलेभ्यः चरुः निर्मीयते। तस्मिन् दुग्धादिकं दत्त्वा त्रिकटुः सैन्धवादिलवणं त्रिकटुः और तेन चाल्यते कपिला क्षीरेण कपिला आज्येन संसाध्य चरुः निर्मीयते। तस्मिन् पञ्चगव्यं दीयते। पञ्चगव्यं सम्मिश्र्य तेन होमः क्रियते अथवा वैकल्पिकेन पञ्चगव्योत्थचरुणा हुतमुच्यते प्रत्यङ्मुखेन कर्तव्यं। प्रत्यङ्मुखः भविष्यति पश्चिमाभिमुखः प्राग्मुखः पश्चिमाभिमुखः पश्चिमाभिमुखः सन् होमादिकं सम्पादयेत्। अस्य मन्त्रस्य वर्णानां देवता पुरा तु मन्त्राणां शक्तयः आसीत्। जकार इत्यादीनां शक्तयः इदानीं मन्त्राणां वर्णानां देवताः। ततस्युर्मन्त्रवर्णेभ्यस्तावत्यो वह्निदेवता प्रत्येकम् आवृतास्तास्तु पञ्चकेन न तब्रुवाम्। तदपञ्चकं प्रत्येकम् आवृतं पञ्चभिः पृथक् पठ्यताम्। प्रत्येकं पञ्चकानां च षोडशावृत्तिरिच्यते। प्रत्येकं षोडशानां च कोटयः परिचारिता इत्येकाक्षरजाता पूर्वादेकस्मात् षोडशात्मकात् एतावत्यस्तु जाता तद्विस्तारं पुनरुद्वहेत्। तत्र पिण्डी जातोक्ता देवतास्तूर्धदृष्टया तिर्यञ्चो भौतिकाप्तोक्ता धातुत्थास्तु भयाननः ऊर्मिजास्तूर्ध्ववदना वदनास्तिर्यश्चात् कोटजा श्रीवा मुखद्वयोपेता गोचरोत्थो स्त्रियो मता अधोमुखास्तु तदीयञ्च इत्युक्तो मूर्तिसङ्ग्रह आभि सर्वाभिरपि च शिखार्बन्ध्यादवेदः व्याप्तरे पररास्तु भावनीयम्। मन्त्रवर्णेभ्यः तावत्यः वह्निदेवताः स्युः। मन्त्रवर्णेभ्यः
अच्छा, क्वचित् काचित्सु पद्धतिषु अत्र मादनबीजं क्लीं बीजम् अपि प्रयुज्यते। क्लां क्लीं क्लूं क्लैं क्लौं क्लः इति मादनबीजम् अत्र प्रयुज्यते। तत्र कस्मिंश्चित् पाण्डुलिप्याम् अस्माभिः अधीतम्। तो अत्र वर्णवेदिभ्यः तावत्यः वह्निदेवता स्युः। एकैकस्य वर्णस्य वर्णेभ्यः वह्निदेवता वह्नयः वह्नि विस्फुलिङ्गाः निर्गच्छन्ति। ताः तु प्रत्येकं न तु ब्रुवां पंचकेन आवृता। एकैका वह्निदेवता पंचभिः वह्निदेवताभिः आवृता वर्तते। तो प्रत्येकं तत् पंचकं पृथक् पंचभिश्च आवृता। पंच एकैकाः वन्यदेवता एका वन्यदेवता पंचभिरावृता। तासु एकैका वन्यदेवता पुनः पंचभिरावृता। तत्र भविष्यति पंच पंच एक पंच पंचविंश पंचविंशति तस्य पुनः पंचगुणितम् एवं कृत्वा आसां संख्या वर्धते। पंचकानां प्रत्येकं च षोडशावृत्तिः इष्यते। एवं पंचकं पंचकानां पंचकं पुनः तस्य पंचकस्य एकैकाया वन्यदेवताया पुनः पंचकम् एवं एकैकं कृत्वा षोडशवारं पंचात्मकत्वं कृते सति षोडशानां प्रत्येकं च कोटयः परिचारिकाः। तो षोडशावृत्ति पंचकानां पंच पंच कृत्वा गुणितं कृत्वा षोडशवारम् आवर्तिते सति एकैकस्य वह्निदेवतायाः कोटिशः कोटयः परिचारकाः सन्ति इति एकाक्षर जात पूर्वात् एकस्मात् षोडशात्मकत्वात् एतावत्यात् जाताः तद्विस्तारं पुनः ऊहयेत। केवलं जातवेदसी इत्यस्य प्रथमं जाकार इत्यनेन वह्निशक्तयः वह्निदेवतायाः गच्छन्ति तासाम् अपरिमितसंख्याकत्वम् एतावता प्रतिपाद्यते। तो अन्येषां तकारस्य वकारस्य दकारस्य कोटि देवताभिः परिवारितत्वं स्वयं ऊहनीयम्। तासां तत्र लिखितं तद्विस्तारं पुनः ऊहयेत। अच्छा, अत्र तत्र तु इन्द्रियजा प्रोक्ता देवता स्थूर्थदृष्टय तिर्यञ्चो भौमिका प्रोक्ता धातुत्था भूय उभयानन। इंद्रियजा देवता भवन्ति ऊर्ध्वदृष्टया। तासां देवतानां का देवता कीदृशी इति तासां दृष्टिभ्यः ज्ञायते। यस्या देवताया दृष्टिः उपरि गता उपरि अवलोक्यते सा भवति देवता। यस्य तिरष्टिना दृष्टिः ताः देवता भवन्ति भौतिकाः। धातुत्था उभयानना, क्वचित् उपरि क्वचित् तिरश्चिना ते भवन्ति धातुत्थिताः वह्निदेवता वर्णदेवता। और ऊर्मिजा तु ऊर्ध्ववदना उभयानना ऊर्मिजा शक्तिभ्यः या दीप्यः जायन्ते ता भवन्ति ऊर्ध्ववक्ता उपरि दृश्वानः। अथ च कोशजातिर्यञ्च कोशेभ्यः निर्मिता तिर्यश्चिना और मुखद्वयोपेता क्लीबा गोचरोत्था स्त्रियः और कोशजाः क्लीबा गोचरोत्था स्त्रियः और तिर्यञ्च अधोमुखा इति मूर्तिसंग्रह उक्तः। तो एकैकस्य अक्षरस्य एकैकस्य पंच पंच कृत्वा षोडशवारं तस्य आवर्तनं कृते सति एकैकस्याः असंख्याताः कोट्याः परिचारिकाः सन्ति। तासां त्रिप्रकाराः ऊर्ध्वमुख्याः तिरश्चीनाः अधोमुख्याः इत्यादि। तिरश्चीना भौतिकाः उभयानना ऊर्मिजा और तिर्यञ्च इति भेदेन तासाम् अवान्तरभेदः अपि अत्र प्रतिपादितम्। इंद्रियाणां चतुश्चत्वारिंशदक्षराणाम् अष्टपदानां ज्ञानेन्द्रिय कर्मेन्द्रिय च उत्पन्नाः दशवर्णा देवता ऊर्ध्वदृष्टयः सन्ति। पंचमहाभूतात्मना भूतात्मका पंचदेवता तिरश्चीना दृष्टयः। सप्तधातात्मका वर्णा उभयदृष्टिनः उपरि अपि येषां दृष्टिर्वर्तते पुरतः अपि वर्तते। षडूर्मिभ्यः उत्पन्ना देवता ऊर्ध्वमुख्यः षड्कोशेभ्यः उत्पन्नाः अधोमुख्यः सम्मुख्यः और मुखद्वययुक्ताः भवन्ति क्लीबा अधोमुख्याः मुखाः भवन्ति देवता स्त्री देवता और तिर्यन्त भवन्ति
अत्र पुंदेवता इत्येतेषां नास्ति उल्लेखः। आभिः सर्वाभिः च शिखाभिः जातवेदसः व्याप्यते परराष्ट्रेषु वृक्षगलं गुल्मलतादिकम्। परराष्ट्रे जातवेदस शिखादिः परराष्ट्रेषु अर्थात शत्रु अमित्र राष्ट्रेषु एभ्यः परराष्ट्राणां वृक्ष गुल्म लता इत्यादीनि व्याप्यन्ते प्रयोगे प्रतिपत्तिमाह आभिः। तो अस्य प्रयोगस्य किं फलम्? परपक्षस्य निग्रह। परपक्षः किं? शत्रुराष्ट्रम्। तो आसां जातवेदसे इति एकैकस्य अक्षरस्य निर्गताभिः वह्निदेवताभिः रश्मीनां पञ्चपञ्चक्रमेण षोडशवारम् आवर्तिते सति एकैकायाः असङ्ख्याता कोटयः या परिचारिकाः सन्ति तासाम् अवान्तर ऊर्ध्वमुख सम्मुख अधोमुख इति भेदेन अवान्तरभेदान् आहत्य ताभिः सर्वाभिः शत्रुराष्ट्रस्य वृक्षगुल्मलतादीनि तत्र व्याप्तानि सन्ति इति भाव्यते इति भावये। आरंभे मानुषाणि नक्षत्रास्युः नक्षत्राण्याभिचारिके। आरंभे यदानीं सर्वादौ मानुषाणि नक्षत्राणि आसुरभानि और दैवतानि यदानीम् आभिचारिकं क्रियते अभिचारादौ मारणमोहन उच्चाटनादौ तत्र मानुषनक्षत्रं नक्षत्राणि स्युः। मानुषनक्षत्राणि किं भवन्ति? पूषा अश्विनी न ये सन्ति किं? दिवाकरमहाभागः जी स्वामी प्रणम्यन्ते। नारायण आदि मध्य अंत्य योनिषु मानुष नक्षत्राः और ये किं सन्त के भवन्ति? मानुष नक्षत्राः आसुर नक्षत्राः देव नक्षत्राः। जी अस्मिन् अश्विनिः रोहिणी मृक्षिरा पुनर्वसु पुष्य एते देवनक्षत्रः। अच्छा। पूर्वात्रय उत्तरात्रय एवमेव एते मनुष्यसंज्ञकानि नक्षत्राणि। पूर्वाषाढ़ उत्तराषाढ़। हाँ जी। कृत्तिकः चित्रा विशाखा मघा आश्लेषा इत्यादयः राक्षससंज्ञकानि नक्षत्राणि। तो अस्य मंत्रप्रयोगे अभिचारिके मानुषाणि नक्षत्राणि और कर्माणि आसुरभानि आसुर नक्षत्राणि और आहतौ दैवानि स्युः। उपसंहारे दैव नक्षत्रम और विस्तारे क्रिया विस्तारे प्रयोगे आसुर नक्षत्राणि और मारण मोहनादि आविचारिक क्रियासु मानुष नक्षत्रे तस्य क्रियायाः आरम्भः क्रियते। अत्र विभागः यः विदत्तम् अन्त्याश्वीन्द्वर्गादिति गुरुहरिमित्रानिलाव्या नाभया देवाः पठ्यतां पठ्यते। अन्त्याश्वी इंद्वर्कादुति गुरुहरिमित्रा निराभया दैवा पूर्वोत्रयी महर विदयो मानुषा परे असुरभा नंदा स्वारविरिक्तासु प्रयोज्या आत्मनि संगरे तम बहुधा प्रोक्तम। अश्विनी पूषा अश्विनी चंद्र सूर्य अदिति गुरु हरि मित्र अनिल नवदेता अधिष्ठिताः रेवती पुष्य स्वाति हस्त पुनसु अनुराधा मृगशिरा श्रवण नाम नक्षत्र दैव नक्षत्राणि अस्मिन् उपसंहारः क्रियते।
पूर्व फाल्गुनी उत्तरा फाल्गुनी पूर्वाषाढ़ा उत्तराषाढ़ा पूर्व भाद्रपद उत्तरा भाद्रपद भवन्ति मानुष नक्षत्र यम शिव ब्रह्म दैवत्य भरणी आर्द्रा रोहिणी मानुष नक्षत्रे अविचारिकं क्रियते और शेषाः ज्येष्ठा शतबीजा मूल धनिष्ठा आश्लेषा कृत्तिका चित्रा मघा विशाखा असुर नक्षत्रे समापन उपसंहारः क्रियते। तो नक्षत्र विचारः इदानीं प्रयोगे तिथयः पठ्यताम्। ये पाऊंगे नंदा प्रारब्ध रिक्तासु प्रयोज्य आत्मनि संग्रहित भद्रासु संग्रहं कुर्या जया तु विशेषता आरेणारभ्य मंदेन प्रयोज्य आदित्य वार्गे संग्रहित संग्रहं योगे तिथयः अर्थात नंदातिथिषु मंत्र साधना आरंभः क्रियते, रिक्तातिथिषु प्रयोगः क्रियते, भद्रातिथिषु आहरणम् अर्थात उपसंहारः क्रियते। विशेषतया जया इत्यादिषु मंत्रस्य संग्रहः क्रियते। मंत्रस्य स्वीकारः भवति जयातिथौ और नंदायां भवति साधनम् और रिक्तायाम् अभिचार प्रयोगः और भद्रायां संहारः। तद्वत् प्रयोग अर्हादिनानि आरेणारभ्य मंदेन प्रयोज्य आदित्य वार्गे संग्रहित संग्रहं कुर्याद् वारे स्वार्थाद्यो सुभि आरः मंगलवासरे अस्त्रमन्त्रस्य आरम्भः। अस्त्रमन्त्र ज्ञातम् अस्यैव अक्षरशः विपरीतं भवति जातवेदस्य विपरीतम् अस्त्रमन्त्रम्। मंगलवारे आरम्भः, शनिवासरे प्रयोगः, रविवासरे आहरणं नाम उपसंहारः। विद्यायाः सञ्चयनं दीक्षा गुरुवासरे शुक्रवासरे वा कुर्यात्। एवं नक्षत्राणां विभागः प्रोक्तं, तिथीनां विभागः प्रोक्तं, दिनानां विभागः प्रोक्तम्। इदानीं राशीनां निर्धारणम्। चिरैर्विसृज्यो अभ्यभतेत स्थिरैः दिनात्मं दिनकृतयुक्तं वारग्रहसमन्वितं कृत्तिकादि च कृत्यान्तं त्याक्रम जातवेदान् अर्थ अन्वयः क्रियते। चरैर्विसृज्य उभयकैः द्वादश आदित्य युताः वार ग्रह नक्षत्र इत्यादि मंत्राणां प्रयोगेन अभ्यासः आरभ्यते। मिथुन कन्या धन मीन इत्यादि द्विस्वभावक राशिषु विसर्जनं क्रियते। मेष कर्कट तुला मकर इत्यादि चर राशिषु किं क्रियते? चर राशिषु संहरणं क्रियते। वृषसिंह वृश्चिक कुंभ स्थिर राशिषु नहीं, वृषसिंह वृश्चिक कुंभ इत्येषु आसु राशिषु संहरणं क्रियते और कर्कट तुला मकर इत्यादिषु संहारः क्रियते। मेष कर्कट तुला इत्यादि संहारः क्रियते और कन्या धन मीन इत्यादिषु विसर्जनं क्रियते और मिथुन कन्या धन मीन इत्यादिषु आरंभः क्रियते। राशीन् अपि विदधाति चरैरिति राशिभिः। तो चर अचर स्थिर कति सन्ति राशीनां स्वभावः? चर स्वभाव नहीं? चत्वारि चत्वारि दिक्पाव चत्वारि तो चरे संहारः, चरे भवति संहारः, विसर्जनम् और द्विस्वभावे भवति विसर्जनं, चरे भवति संहरणं, चराचरे द्विस्वभावे भवति विसर्जनम् और अचरे भवति आरम्भः। कृत्तिकादि च कृत्यान्तं कृत्याश्रम जातवेदसः पठ्यताम्। दत्तत्रात्मा हुताशा क्याप्तिथ्यात्मे इंदुरुदारताभ्यां करोति दिनकृत विसर्गादानि कर्मणि इत्येष निपुणो मनसि प्रयोगादन्यात्मात्मः। अदेव पठ्यताम्। ईशोनं जात रक्षा निग्रह कर्मणोरनुपरां वक्ता प्रधानाकृति प्रख्या मंत्र विधान विच्छदिति
द्वितीय कदोपैकादथा संस्थाप्यत्रमसो अक्षरो दितिरुदि शक्तिर्जपे द्वामनं सम्यग् वाजो यादनो प्रतिगतं सिद्धै चित्तमाराधयेत् सीता यो मत्स्य यदा हस्ता मयि साध्य संयुतकुलाते वैदिककारिष्टसमिक्षकोद्रवकैः सत्सन्देयेत् च उत विनिमय। कोद्रव किं भवति कोद्रव भवन्ति माकः यद्वा क्वचित् कोद्रवः इति मृणालदण्ड इति कमलकगडी इत्यस्य कोद्रव इति पर्यायः। कोद्रवैः नक्षत्रात्मा हुताशस्यातिथ्यात्मेन्दुरुदाहृतः ताभ्यां करोति दिनकृत विसर्गानन्दकर्मणि इत्येष निपुणो मंत्री प्रयोगाद अन्यथात्मः। एवं नक्षत्रादि नक्षत्राणि भवन्ति हुताशः अर्थात अग्न्यात्मक और तिथि ही भवति इंदुः चंद्रात्मकः और विसर्गः भवति दिनकृत सूर्यः भवति विसर्गादान इत्यादि। विसर्गादानं विसर्गः जलस्य विसर्गः। वर्षत्येष तपत्येष ये बोलते थे आदित्यहृदयं केनचित् अधीतं न वा। वर्षत्येष तपत्येष पायत्येष गवस्तिभिः। वर्षत्येष तपत्येष पायत्येष गवस्तिभिः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम्। वर्षत्येष तपत्येष पायत्येष गवस्तिभिः। गवस्तिभिः सूर्यः स्वरश्मिभिः आददाति। वर्षत्येष वर्षति जलं वर्षति समुद्रात् जलम् आददाति आयच्छति। पायत्येष तपत्येष वर्षत्येष गवस्तिभिः एष ब्रह्मा च विष्णुश्च किम् आदित्यहृदये वर्तते। ताभ्यां करोति दिनकृत विसर्गादानकर्मणि इत्येष निपुणो मंत्री प्रयोगाद अन्यथात्मः। एवं ज्ञात्वा अर्थात नक्षत्राणां वक्यात्मकत्वं तिथीनां चंद्रात्मकत्वं राशीनां तिथीनां चंद्रात्मकत्वं राशीनां सूर्यात्मकत्वं सूर्यस्य च आदान विसर्ग इत्यादि कर्मस्य प्रेरकत्वम् इति ज्ञात्वा एव अस्य विपरीते अस्त्रादिकर्मणाम् अस्य जातवेदसमन्त्रस्य अस्त्रमन्त्रस्य प्रयोगं कुर्यात् नो चेत् मन्त्रः अनुष्ठातुम् एव प्रत्युत मारयति इति अद्य एतावता विरमिष्यामः। ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानन्दघनस्वात्म परमार्थावभाग नारायण आचार्य चरण कमल। दूसरा नु सुनते हिन्यांसं चित्रकूटेव रामसलय महाभाग देहल्यां सन्ति चित्रकूटेव चित्रकूटे सन्ति स्वामीजन। So, No, Nanans. no.